पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अन्तिमवर्गे वयं कियत्पर्यन्तम् एकनिमेषः अधिकरणविचारे च अधिकरणविचारे च वन 989 अधिकरण विचाले। अस्तु, तत्र तत्सूत्रम् इदानीं दृष्टम् अस्माभिः। इदानीम् वर्तमेतदीतस्ततः गच्छति। अग्रिमं सूत्रम् अस्ति एकाद्धो ध्यमुञ्यन्यतरस्याम् इति अग्रिमं सूत्रम्। एतत् सूत्रं बहु विचित्रं दृश्यते, परन्तु रूपाणि भवन्तः जानन्ति, एकतः इत्यादि रूपाणि भवन्तः जानन्ति। तत्र एकाद्धो ध्यमुञ्यन्यतरस्याम् इति अग्रिमं सूत्रम्। तत्र एकात् धः ध्यमुञ् अन्यतरस्याम् इति पदच्छेदः। एकात् धः ध्यमुञ् अन्यतरस्याम् इति पदच्छेदः भवति। तत्र अनुवृत्ति अस्ति। अनुवृत्तौ तत्र किं किं भवति? तद्धिताः इति अधिकारः अस्ति। अनुवृत्ति अपेक्षया अधिकारः अस्ति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति तत्र अधिकारः भवति। तर्हि तत्र इदानीं पश्यामः। सूत्रार्थः तु तत्र एकात् धः इति छेदः। पश्यतु, तत्र एकात् धः इति तत्र छेदः। तदनन्तरं पुनः धा शब्दस्य ध इति पंचमी एकवचनम् एकशब्दात् परस्य धा प्रत्ययस्य ध्यमुञ्यादेशः स्यात् इत्यर्थः। ध्यमुञ् स्यात् इत्यर्थः। तत्र सूत्रार्थः एवं भवति। एक शब्दात् परस्य धा प्रत्ययस्य किं भवति? ध्यमुञ्यादेशः स्यात् इत्यर्थः। ध्यमुञ्यादेशः भवति इत्यर्थः। धः इति धा इत्यस्य षष्ठी एकवचनम् अस्ति सूत्रे। धा इति धः इति धा इत्यस्य षष्ठी एकवचनं भवति। तर्हि तत्र अधिकरणविचाले च इति सूत्रेण धा प्रत्ययः विधीयते। तस्य धा प्रत्ययस्य ध्यमुञ् इति आदेशः भवति इत्यर्थः। तत्र पश्यतु, एकशब्दः। सूत्रार्थः स्पष्टः। उदाहरणं पश्यामः। उदाहरणे एवमस्ति। एकशब्दात् अधिकरणविचाले च इति सूत्रेण धा प्रत्ययः भवति। धा प्रत्ययस्य स्थाने अनेन सूत्रेण ध्यमुञ् इति आदेशः भवति। ध्यमुञ् इति आदेशे अनुबन्धलोपानन्तरं ध्यम इति अवशिष्यते। ध्यम इति अवशिष्यते।
ध्यम इति अवशिष्यते तत्र। ध्यम इति अवशिष्यते तर्हि एकाध्यम एकाध्यम इति स्थिते ञित् अस्ति आदिवृद्धि तर्हि ऐकाध्यम ऐकध्यम इति रूपं भवति। ध्यम ऐकध्यम इति रूपं भवति। एकं रूपम् ऐकध्यम इति रूपं भवति। अन्यतरस्यामिति अस्ति वैकल्पिकः नियमः। वैकल्पिकः नियमः अस्ति इति कृत्वा तत्र एवं भवति। ऐकध्यम इति एकः पक्षः, तदनन्तरं पुनः धा प्रत्ययः भवति चेत् एकथा इति रूपं भवति। एकथा इति रूपम्। द्वित्रियोश्च धमुञ्य, द्वित्रियोश्च धमुञ्य, द्वि अनन्तरं त्रि, द्वित्रियोः तत्र धमुञ्य, धमुञ्य च तत्र धः इति अनुवर्तते। संख्यायाः विधार्थे धा इति सूत्रात् धा शब्दस्य अनुवृत्ति, अन्यतरस्याम् इति अनुवृत्ति भवति। तत्र एकाद्धो धमुञ्यन्यतरस्याम् इति तदपि भवति। तदनुसारं किं भवति तत्र विधार्थे एवं अधिकरण विचाल इति विहित द्वि त्रि संबंधी था प्रत्ययस्य स्थाने धमुञ्यादेशः भवति इत्यर्थः। आभ्याम्, आभ्याम् इत्युक्ते द्वित्रिभ्यां, था इत्यस्य धमुञ्य स्यात् वा विकल्पेन। विकल्पेन भवति इति सूत्रार्थः। तत्र षष्ठी पंचम्यर्थे था इति अन्यतरस्याम् इति च अनुवर्तते। आभ्याम्, आभ्याम् इति आभ्यां परस्य था इत्यस्य, आभ्याम् इत्युक्ते द्वित्रिभ्याम् इत्यर्थः। द्वि इत्यस्य तथा त्रि इत्यस्य पुनः द्वि इत्यस्मात् त्रि इत्यस्मात् परस्य था इत्यस्य थमुञ्य वा स्यात् विकल्पेन भवति इत्यर्थः। विकल्पेन भवति इत्यर्थः तत्र। तर्हि तत्र रूपं कथं भवति इति पश्यामः। द्वि इति शब्दः द्विप्रकारम्, द्विप्रकारम् इत्यर्थे द्वि इति शब्दः द्विशब्दात् धा इति प्रत्ययः, पूर्वं तद्भवन्तः जानन्ति अधिकरण संख्यायाः विधार्थे वा इत्यादि अर्थे तत्र तत्र द्वि धा पक्षे धमुञ्यादेशः, पक्षे धमुञ्यादेशः, पक्षे धमुञ्यादेशः। तर्हि तत्र किं भवति? द्वि धमुञ्यादेशः मतलब धम इति अवशिष्यते। धम तर्हि द्विधम, द्विधम इति स्थिते द्वैधम आदिवृद्धि द्वैधम इति रूपं भवति। द्वैधम इति रूपम्। तद्वैकल्पिकमस्ति। यदि धा प्रत्ययः भवति चेत् द्विधा, तद्रूपं तु अस्माभिः पूर्वं दृष्टमस्ति। चतुर्था पञ्चधा इव द्विधा। तद्धितश्च सर्वविभक्ति इति अव्ययसंज्ञा भवति। अव्ययदा सुपः इति सुप्लोपः भवति। तत्र द्विधा इति रूपमस्ति, द्वैथम् इति रूपमस्ति। एवमेवं त्रिशब्दात् त्रैथम् अनन्तरं त्रिधा इति रूपद्वयं भवति। त्रैथम्, त्रि इति शब्दः, त्रि इति शब्दात् था, था इत्यस्य स्थाने विकल्पेन थम्, थमुञ्य आदिवृद्धि त्रैथम् इति शब्दः। त्रिप्रकारम् इत्यर्थः। एवमेवं त्रिधा
इति शब्दः त्रिधा वयं वदामः खलु यदा द्विधा विभक्तं त्रिधा विभक्तम् अथवा त्रिधा भवन्ति इत्यादि प्रयोगाः एव धमुन्यतरस्यां धमुजन्तात् स्वार्थे डदर्शनम् इत्यपि अस्ति धमुजन्तात् स्वार्थे डदर्शनम् इति एकं वार्तिकम् अर्थात् तत्र धमुन्य प्रत्ययान्त शब्दात् स्वार्थे किं भवति डप् प्रत्ययः अपि भवति डदर्शनं कुत्रचित् दृश्यते तथा इत्यर्थः तदेव डदर्शनम् इति उक्तम् दृशिग्रहणं दर्शनं डदर्शनम् इत्युक्ते तत्र दर्शनशब्दस्य प्रयोगेण एतत् ज्ञातव्यम् एवं सर्वदा दृश्यते सर्वत्र दृश्यते इति तु नास्ति कुत्रचित् दृश्यते इत्यर्थः कुत्रचित् दृश्यते इति तदेव क्वचिदेव अयम् इति क्वचिदेव अयम् इति तत्र उक्तम् तत्र कथं रूपं भवति इति पश्यामः तत्र ड इति भवति चेत् टिलोपः भवति द्वैधम् इति अस्ति तत्र तस्य उदाहरणमस्ति पथि द्वैधानि तृणानि इति द्वैधानि इति तृणानि इति योजनीयं तर्हि पथि द्विप्रकारकाणि तृणानि सन्ति इति द्वैधानि इति पथि द्वैधानि इति तत्र अव्ययनियमः तत्र न भवति तेन कारणेन द्वैधानि इति भवन्ति तत्र द्वैध शब्दः तु अस्ति एव अस्माकं द्विधा शब्दः अस्ति अथवा द्वैधम् इति शब्दः धमुन्य सत्यं धमुन्य अस्ति द्वैधं शब्दात् डप् प्रत्ययः अकारः भवति डकारः भवति इति डित्वसामर्थ्यात् टिलोपः भवति तर्हि तत्र किं रूपं भवति द्वैध आ द्वैध आ इति भवति चेत् तत्र द्वैधं त्रैधम् इत्यादि रूपाणि भवन्ति डप् प्रत्ययान्तः शब्दः अव्ययसंज्ञकः नास्ति डप् प्रत्ययान्तः शब्दः अव्ययशब्दः नास्ति लिङ्गवचनादीनां प्रवृत्ति तत्र भवति कारणं तत्र अव्ययसंज्ञा तत्र न भवति तसिलादयः प्राक्भाषपः इत्यस्य अपि तत्र प्रभावः न भवति तेन कारणेन उदाहरणं पश्यतु तत्र द्वैधानि इति बहुवचने उदाहरणं दत्तमस्ति तत्र द्वैधं पथि द्वैधानि तृणानि इति द्वैधानि तृणानि इत्युक्ते द्विप्रकारकाणि तृणानि इत्यर्थः प्रकारकाणि इत्यर्थः तावदेव अस्ति तर्हि एतावदेव वक्तव्यमस्ति तत्र एवम् अस्ति वस्तुतः तसिलादयः प्राक्पार्श्वः इति सूत्रमस्ति तावत्पर्यन्तं तत्र अव्ययत्वं शक्यमस्ति डप् प्रत्ययान्तस्यापि अव्ययत्वं भवितुम् अर्हति परन्तु इदानीं भाष्यकारस्य वचनमस्ति द्वैधानि इति भाष्यकारस्य प्रयोगः अस्ति भाष्यकारस्य प्रयोगः अत्र प्रमाणं तेन कारणेन पथि द्वैधानि इति वयं स्वीकृतवन्तः स्वभावतः सत्त्ववचनत्वेन अव्ययत्व असम्भवात् द्वैधानि इति भाष्यप्रयोगाच्च इति मनोरमायाम् अस्ति तेन भाष्यप्रयोगेण तदेव तत्र एवं प्रश्नः अस्ति
तसिलादयः प्राक्पापः इति डप्रत्ययान्तस्यापि अव्ययत्वं न च शङ्क्यं स्वभावतः सत्त्ववचनेन अव्ययत्वसम्भवात् द्वैधानि इति भाष्यप्रयोगाच्च तत्र भाष्यप्रयोगं भाष्यप्रयोगः प्रमाणं तत्र तथा भवति इति अग्रिमं सूत्रम् एथाच्च अग्रिमं सूत्रम् एथाच्च एथाच्च इति अग्रिमं सूत्रम् एथाच्च एथाच्च इति एथात् इत्युक्ते तत्र एथाच्च एथाच्च च एथात् न एथाच्च च एथाच् इति प्रत्ययः विधीयते द्वित्रिभ्यां परस्य धा प्रत्ययस्य एथाच् इति आदेशः स्यात् इति अर्थः द्वित्र्योः इति अनुवर्तते धः इति अनुवर्तते अन्यतरस्याम् इति अनुवर्तते किं किम् अनुवर्तते द्वित्र्योः धः अन्यतरस्याम् इति अनुवर्तते तत्र पश्यतु सूत्रार्थं तु बालमनोरमायाम् अस्ति तत्र कथमस्ति द्वित्रिभ्यां परस्य धा प्रत्ययस्य एत् इति आदेशस्य सोऽपि स्वार्थे अस्ति तत्र पश्यतु पञ्चम्यास्तसिल इत्यारभ्य एदाच इत्यन्तप्रत्ययानाम् अव्ययत्वम् इति भवति पञ्चम्यास्तसिल इत्यारभ्य एदाच इत्यन्तैः विहितप्रत्ययान्तानाम् अव्ययत्वम् इति तत्र पश्यामः सूत्रार्थः स्पष्टः द्वित्रिभ्यां परस्य धा प्रत्ययस्य एधजित्यादेशः स्यात् इत्यर्थः उदाहरणमस्ति द्वेधा त्रेधा इत्यादि द्वेधा इत्यपि प्रयोगः भवति द्विधा इव द्वेधा अपि अस्ति तत्र त्रेधा अपि अस्ति कथं भवति इति पश्यामः द्विधा द्वि शब्दात् द्विधा तर्हि तत्र त्रिधा इति भवति अस्तु तर्हि तत्र एकनिमेषः द्विधा इति भवति था इत्यस्य स्थाने किं भवति इदानीम् एथाच् इति भवति एथाच् इत्यस्य चकारः लुप्यते एथा इति भवति द्वि एथा यस्य इति च इति सूत्रेण इकारस्य लोपः भवति तर्हि द्वेधा इति रूपं भवति द्वेधा अनन्तरं त्रेधा इति एवं रूपाणि भवति त्रिधा इति था इत्यस्य स्थाने एथा भवति त्रि एथा इकारस्य लोपे त्रेधा इति त्रेधा इति अग्रिमं सूत्रं याप्ये पाशप् इति अग्रिमं सूत्रं याप्ये पाशप्
याप्ये पाशं तद्धिताः इत्यादि सर्वम् अर्थः तत्र स्वीकरणीयः। याप्यः नाम कुत्सितः इत्यर्थः। याप्यो नाम कुत्सितः, याप्यो नाम कुत्सितः इत्यर्थः। कुत्सिते अर्थे इत्यर्थः, कुत्सिते अर्थे, कुत्सिते अर्थे। याप्यः कुत्सितः तत्र अमरकोशे अस्ति निकृष्ट प्रतिकृष्ट प्यावमाधवः इति अमरः कुत्सिते विद्यमाने स्वार्थे नाशः स्यात्। कुत्सिते विद्यमानात्, कुत्सिते विद्यमानात् स्वार्थे चिकित्सकः पाशम् इति तत्र एक भिषक्पाशः इति तत्र सूत्रः एवमस्ति। निन्दार्थे वर्तमान प्रथमान प्रातिपदिकात् पाशं प्रत्ययः भवति। निन्दार्थे वर्तमानात् अत्र निन्दा निन्दितकर्म करोति। कुत्सितः भिषक्, कुत्सितः भिषक् अर्थात् सः कुत्सितः अस्ति, निन्दितकर्म करोति, तादृशः अधिकं फीस् स्वीकरोति अथवा किमपि तादृशम् अयोग्यं कार्यं करोति इति निन्दितः भिषक् अस्ति सः। तर्हि भिषक्पाशः इति भवति। भिषक्पाशः, पाशः इति शब्दः कुत्सितार्थे प्रत्ययः पाशः। तर्हि भिषक् इति शब्दात् पाशक्। पकारस्य संज्ञालोपः। भिषक् पाश, भिषक्पाश सुप्रत्ययरुत्वे विसर्गे भिषक्पाशः। नाम इदानीम् अव्ययप्रकरण अव्ययविषयः तावत् समाप्तः पर्यन्तम् एतावत् पर्यन्तम्। अत्र इदानीं सुप्रत्ययरुत्वे विसर्गे भिषक्पाशः इति रूपं भवति। भिषक्पाशः इत्युक्ते कुत्सितः, कुत्सितः भिषक् इति अर्थः। भिषक्पाशः इति प्रयोगः भवति। पूरणात् भागे इति अग्रिमं सूत्रम्। पूरणात् भागे, पूरणात् भागे ज्ञाप्तिपदिकात् प्रत्ययः परश्च इति सर्वं यथापूर्वम् अनुवर्तते। तत्र पूरण प्रत्ययः शब्दः। पूरण पूरणार्थकः तीय प्रत्ययः जानीमः। तीय प्रत्ययः पूरणार्थकः प्रत्ययः, द्वितीय तृतीय इत्यादि वयं जानीमः। तर्हि पूरणार्थकः तीय प्रत्ययान्तात् भागे विद्यमानात् स्वार्थे अन् स्यात्। प्रत्ययान्तात् पुनः अन् इति प्रत्ययः भवति। मनोरमायां सूत्रार्थः अस्ति। पूरणार्थक तीय प्रत्ययान्तात् भागे विद्यमानात् स्वार्थे अन् स्यात् इति सूत्रार्थः। पूरणार्थक तीय प्रत्ययान्त शब्दः। तस्मात् भागे विद्यमानात् स्वार्थे अन् स्यात् इति। तत्र एवमस्ति। अन्विधिना कः लाभः इत्युक्ते तत्र तियादीकक् स्वार्थे न, तत्र अन्विधिना तत्र स्वरे विशेष इति स्वरविशेष निमित्तं तत्र अन्विधि भवति इति आशयः। स्वरे विशेषः, स्वरे विशेषः अस्ति। अर्थात् तत्र अन्विधेः प्रयोजनं नाम स्वविशेषः अस्ति। नित्यादि नित्यम् इति स्वरे नियमः अस्ति। तत्र स्वर नियमार्थम् अयं शब्दः अत्र प्रत्ययः दत्तमस्ति। तत्र इति स्वरे भेदः। अग्रे पश्यामः। तर्हि तत् कथं भवति रूपम् इति पश्यामः।
द्वितीयो भागः इत्यर्थे द्वितीयो भागः इत्यर्थे द्वितीयः, तृतीयो भागः इत्यर्थे तृतीयः। पश्यतु तत्र द्वितीयः इति प्रयोगः। द्वितीयः द्वेतीयः इति सूत्रं स्मरतु। द्वेस्तीयः इति तीय प्रत्ययान्तः शब्दः। एवं त्रेः त्रेः इति सूत्रेण तत्रापि त्रेः सम्प्रसारणं च इति सूत्रमस्ति। त्रेः सम्प्रसारणं च इति सूत्रेण तत्रापि तीय प्रत्ययः अनन्तरं सम्प्रसारणं च भवति। अस्तु, तर्हि द्वितीय शब्दात् अन् प्रत्ययः भवति। तृतीय शब्दादपि अन् प्रत्ययः भवति, नकारस्य लोपः भवति। द्वितीय आ, तृतीय आ, यस्येति च इति सूत्रेण अकारलोपः भवति उभयत्र। तर्हि द्वितीय आ द्वितीय, तृतीय आ तृतीय इति रूपं भवति। तस्मात् प्रथमा एकवचने सुप्रत्ययरूपे विसर्गे द्वितीयः तृतीयः इति प्रयोगः भवति। भागार्थे भवति अयं प्रयोगः। द्वितीयः भागः, तृतीयः भागः इत्यादि प्रयोगः। अन् प्रत्ययस्य वैशिष्ट्यं नाम तेन स्वरे विशेषः भवति। तीय प्रत्ययान्तेभ्यः शब्देभ्यः ईकक् इति प्रत्ययः अपि स्वार्थे वाच्यः इति वार्तिककारस्य मतम्। तियादीकक् स्वार्थे वा वाच्यः इति वार्तिकम्। वार्तिकद्वयम् अस्मिन् प्रकरणे अस्ति। तत्र तियादीकक् स्वार्थे वा वाच्यः इति एकं वार्तिकम्। वार्तिकस्य अर्थः अर्थमिदम्। इष्टं साम इति सूत्रभाष्ये स्थितं वार्तिकस्य स्थाननिर्देशः महाभाष्ये इष्टं साम इति सूत्रे तत्र तद् वार्तिकम् आगतमस्ति। वार्तिकस्य अर्थः एवमस्ति। तीय प्रत्ययान्तात् शब्दात् स्वार्थे ईकप्रत्ययः स्यात्। तीय प्रत्ययान्तात् शब्दात् स्वार्थे ईक प्रत्ययः विकल्पेन वाच्यः इति वार्तिकस्य द्वितीय शब्दात् स्वार्थे ईक प्रत्ययः भवति। द्वितीय शब्दात् स्वार्थे ईक प्रत्ययः भवति। तर्हि द्वितीय ईक इति भवति। ईकक् मध्ये ईक इति अवशिष्यते। ईकक् इत्यत्र परन्तु कित् अस्ति इति कृत्वा आदिवृद्धिः भवति। द्वितीय इत्यस्य स्थाने द्वितीय ईक इति भवति। तर्हि द्वितीय द्वैतीय अभवत्, ईकक् भवति। यस्येति च इति अकारलोपः द्वैतीयीक इति भवति। द्वैतीयीक इति रूपं सुप्रत्ययरूपे विसर्गे द्वैतीयीकः इति रूपं भवति। वैकल्पिकमस्ति, ईकक् वैकल्पिकमस्ति महोदय। तत्र ईकक् इति प्रत्ययः चेत् ह्रस्व कथं द्वैतीयीक इति? ईकक् अस्ति, ईकक् अस्ति। आम्, ह्रस्वः नास्ति खलु, दीर्घः अस्ति खलु। द्वैतीयीकः इति अस्ति। अच्छा, मम पुस्तके द्वैतीयीकः इति अस्ति। पश्यतु अत्र अत्र स्पेलिंग् मिस्टेक् अस्ति। द्वैतीयीकः तत्र अहं चिन्तयामि रसः दीर्घः अस्ति चेत् ह्रस्व कथम्। अस्तु महोदय। द्वैतीयीकः इति भवति, दीर्घः भवति तत्र। द्वितीयः इति भवति। तृतीय शब्दात् किं भवति? तार्तीयीकः इति रूपं भवति। द्वितीय शब्दात् तार्तीयीकः तृतीय। तृ इत्यस्य वृद्धिः भवति चेत् तार् इति भवति। तार्तीयीकः तृतीय
तार्तीया ईकक् यस्य चेति आकारलोपः तार्तीय ईक तार्तीयिक इत्युक्ते तृतीयम् इत्यर्थः तृतीयः भागः इत्यर्थे तार्तीयिकः इति तृतीयः इत्यर्थः सः इतोपि एकः वार्तिकमस्ति न विद्यायाः इति तत्र द्वितीया विद्यार्थक द्वितीया एवं तृतीया इति शब्दाभ्याम् ईकक् प्रत्ययः न भवति इति एकः निषेधः अपि अस्ति तत्र विद्यार्थे वाच्ये द्वितीया विद्या तृतीया विद्या इति चिन्तयन्तु तर्हि द्वैतीका विद्या अथवा तार्तीका विद्या इति प्रयोगः न भवति तत्र अस्य ईकक् निषेधः अस्ति न विद्यायाः इति विद्यार्थक द्वितीय अथवा तृतीय शब्दाभ्याम् ईकक् प्रत्ययः न स्यात् इति वार्तिकस्य अर्थः ईकक् प्रत्ययः न स्यात् द्वितीया तृतीया विद्या इति अर्थः भवति द्वितीया विद्या तृतीया विद्या इति भवति तावदेव वक्तव्यमस्ति तस्मिन् विषये तर्हि पुराणात् भागे तियादन् इति सूत्रं तत्र समाप्तम् अग्रिमं सूत्रं प्रागेकादशभ्यो छन्दसि प्रागेकादशभ्यो छन्दसि इति अग्रिमं सूत्रम् तत्र प्राक् एकादशभ्यः अन् छन्दसि प्राक् एकादशभ्यो अछन्दसि तत्र एकनिमेषः द्वितीया तृतीया शुद्धमन्त्रेण दीर्घत्व चतुर्थ आदि विषयमिदम् इत्यभिप्रत्ययः मम एक प्रश्लेषः अस्ति खलु तत्र प्रागेकादशभ्यो अन्य इति अस्ति मुद्रणदोषः अस्ति तदेव कन्फ्यूस् अभवत् अहं यदा अत्र PDF दृश्यते तत् PDF मध्ये एकः वर्णः लुप्तः अस्ति तदेव अहं तस्य कनेक्ट् कर्तुम् अहं कष्टम् अनुभवामि स्म प्रागेकादशभ्यो अत्र पश्यतु प्रागेकादशभ्यो अन्य इति अस्ति अन्य छन्दसि इति अस्ति प्राग् अर्थात् प्राग् एकादशभ्यो छन्दसि इति प्रत्ययः परन्तु अन्यति छन्दसि इति छकारः भवति इति कृत्वा नकारस्य ञकारादेशः भूत्वा एकादशभ्यो अञ्छन्दसि इति सूत्रमस्ति अत्र सूत्रस्य मुद्रणे दोषः तत्र एक छ इति पूर्वम् एक ञकारः अपि अस्ति तत्र तदेव सूत्रं प्रागेकादशभ्यो अन्य छन्दसि इति अस्ति अन्य इति नास्ति अन् भवति तद् चेत् अन् भवति नकारस्य चकारेण स्तोष्टमाश्रुः इति तत्र ञकारादेशः मध्ये अहं किञ्चित् स्थगितवान् एतदर्थं पुस्तके स्यात् कदाचित् तद् महाभाष्ये दृष्टं साम इत्यत्र वार्तिकमस्ति इति तद् श्लोकरूपेण वार्तिकमस्ति तत्र दत्तमासीत् पुस्तके तत्र मम किञ्चित् दृष्टिः गता इति दृष्टं सामन्यजाते च प्यण्डिर्वा विधीयते इयादीकक्न विद्याया गोत्राद् अङ्कवत् इष्यते इति श्लोकवार्तिकं तत्र दत्तमस्ति तद् आगतम् अस्तु नाम तत् प्राक् एकादशभ्यः अन् छन्दसि इति तत्र सूत्रात् पदच्छेदः
पूरणात् भागे इति अनुवर्तते, अन् इति अनुवर्तते, तद्धिताः ज्ञाप्रातिपदिकात् इत्यादि सर्वं यथा पूर्वम्। तत्र अञ्छन्तसि अस्तु, आरम्भं करोतु रेकार्डिङ्ग्। तर्हि पूरणप्रत्ययान्तात् भागे अन् इति सूत्रार्थः। पूरणप्रत्ययान्तात् भागे अन् स्यात् इति सूत्रार्थः। तत्र द्वितीय तृतीय शब्दाभ्यां पूर्वसूत्रेण सिद्धत्वात् चतुर्थादि दशम शब्द पर्यन्त विषयकमिदम् इति अभिप्रेत्य तत्र उदाहरणानि चतुर्थः पंचमः इत्यादि उदाहरणानि दत्तानि सन्ति। सूत्रार्थः पूरणप्रत्ययान्तात् भागे अन्, परन्तु कुतः प्राक् एकादशभ्यः पूर्वपर्यन्तम् इत्युक्ते दशमपर्यन्तम् इत्यर्थः। तदेव मनोरमायां तत्र दत्तमस्ति। द्वितीय तृतीय शब्दाभ्यां पूर्वसूत्रेण सिद्धत्वात् चतुर्थादि दशशब्द पर्यन्तम् अभिप्रेत्य उदाहरति। चतुर्थः इति शब्दः, चतुर्थः इति शब्दः। तत्र चतुर्थः भागः इति चतुर्थशब्दात् अन्, चतुर्थशब्दात् अन्, चतुर्थशब्दात् अन् भवति चेत् तत्र किं भवति? चतुर्थशब्दात् अन् भवति, तर्हि अकारः यस्येति चेत् अकारलोपः चतुर्थः सुप्रत्ययरुत्ते विसर्गे चतुर्थः इति भवति। एवमेवं पंचमः भागः इत्यर्थे पंचशब्दात् मम गृहं पूर्वमुखी गृहम् अस्ति। तेन कारणेन सूर्यप्रभाम् उपरितनप्रकोष्ठे उपविशामि इति पूर्णं आतपः आयाति। अद्य आतपदिवसः। अस्तु, पंचमः। षष्ठ अष्टमाभ्यां ञच इति अग्रिमं सूत्रम्। षष्ठ अष्टमाभ्यां ञच, षष्ठ अष्टमाभ्यां ञच, चकारग्रहणात् अन् च, अन् प्रत्ययः अपि भवति। षष्ठशब्दात् अष्टमशब्दात्, षष्ठशब्दात् अष्टमशब्दात् च किं भवति? ञ प्रत्ययः स्यात् इत्यर्थः। भागार्थे वर्तमानात् षष्ठ अष्टमशब्दाभ्यां कारण तत्र अञ्छन्दसि इति अनुवर्तते, अनन्तरं भागे इत्यादि तत्र भवति। तर्हि ञप्रत्ययः अपि भवति, अन् प्रत्ययः अपि भवति। तेन षष्ठः इत्यपि रूपं भवति, षष्ठः इत्यपि रूपं। यदि ञप्रत्ययः भवति षष्ठशब्दः, षष्ठशब्दात् किं भवति? षष्ठशब्दात् ञप्रत्ययः भवति। ञप्रत्ययः भवति चेत् ञकारः इत् भवति। अ षष्ठ अ
आदिवृद्धि शाष्ठ आ यस्यति च इति अकारलोपः शाष्ठः इति रूपं भवति ञप्रत्यये षष्ठः भागः इत्यर्थे शाष्ठः अन् प्रत्ययः भवति चेत् षष्ठः इत्येव भवति तत्र आदिवृद्धि न भवति इत्यर्थः एवमेव अष्टमशब्दादपि एवमेव भवति अष्टमशब्दात् ञप्रत्ययः भवति चेत् आदिवृद्धि भूत्वा अष्टमः इति रूपं भवति अन् प्रत्ययः भवति चेत् आदिवृद्धिः न भवति अष्टमः इति मानपश्वङ्कयोः कन्लुकौ च इति पश्यामि एतत् किञ्चित् दीर्घविवरणमस्ति अत्र वयम् अत्र तिष्ठामः इदानीम् अग्रिम एतस्य सूत्रस्य विवरणम् अग्रिमे सप्ताहे अग्रिमे श्वः कुर्मः।